श्रीमन्महाभारते आदिपर्वणि पौलोमपर्वे अथ चतुर्थोऽध्यायः। कथाप्रवेशः। लोमहर्षणपुत्र उग्रश्रवाः सौदिः पौराणिको नैमिषारण्ये शौनकस्य कुलपते द्वादशवार्षिके सत्रे ऋषीन् अभ्यागतान् उपतस्ते। पौराणिकः पुराणे कृतश्रमः स कृताञ्जलिः तानुवाच। किं भवन्तः रोतुमिच्छन्ति किमहं ब्रवाणीति। तं ऋषयः ऊचुः परमं लौमहर्षणे वक्ष्यामः त्वां नः प्रतिवक्ष्यसि वचः शुश्रूषतां कथायोगं न कथायोगे। तत्र भगवान् कुलपतिस्तु शौनकोऽग्निशरण्यमध्यास्ते योऽसौ दिव्याः कथा वेददेवतासुरसंश्रिताः मनुष्योरगन्धर्वकथा वेद च सर्वशः। स चाप्यस्मिन् मुखे सौदे विद्वान् कुलपतिर्द्विजः दक्षो धृतव्रतो धीमान् शास्त्रे चारण्यके गुरुः सत्यवादी शमपरः तपस्वी नियतव्रतः सर्वेषामेव नो मान्यः स तावत् प्रतिपाल्यताम्। तस्मिन्नध्यासरि गुरौ आसनं परमार्चितं ततो वक्ष्यसि यत्त्वां स प्रक्ष्यति द्विजसत्तमः। सौतिरुवाच एवमस्तु गुरौ तस्मिन् उपविष्टे महात्मनि तेन पृष्टः कथाः पुण्या वक्ष्यामि विविधाश्रयाः। सोऽथ विप्रर्षभः सर्वं कृत्वा कार्यं यथाविधि देवान् वाग्भिः पितॄणद्भिः तर्पयित्वा जगामः यत्र ब्रह्मर्षयः सिद्धाः सुखासीना धृतव्रताः यज्ञायतनमाश्रित्य सूतपुत्रपुरःसराः ऋत्विक्ष्वतसदस्येषु सवै गृहपतिस्तथा उपविष्टेषु उपविष्टः शौनकोऽथाब्रवीदिदम्। इति श्रीमहाभारते आदिपर्वणि पौलोमपर्वणि कथाप्रवेशो नाम चतुर्थोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।